श्री गुरुभ्यो नमः हरिः ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ तत्सयोरावृणीमहे यातु यज्ञाय यातु यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तु द्विपदे शं चतुष्पदे ॐ पृथिवी शान्ता साग्निना शान्ता सामे शान्ता शुचगुं शमयतु अन्तरिक्षगुं शान्तं तद्वायुना शान्तं तन्मे शान्तगुं शुचगुं शमयतु या शान्ता सादित्येन शान्ता सामे शान्ता शुचगुं शमयतु ॐ शान्ति शान्ति शान्तिः